ఓం శ్రీ మాత్రే నమః. శ్రీ దుర్గా ఆపదుద్ధారాష్టకం. నమస్తే శరణ్యే శివే సానుకంపే నమస్తే జగద్వ్యాపికే విశ్వరూపే నమస్తే జగద్వంద్య పాదారవిందే నమస్తే జగత్తారిణి త్రాహి దుర్గే నమస్తే జగच्चिन्त्यमानस्वरूपे नमस्ते महायोगी विज्ञानरूपे नमस्ते नमस्ते सदानन्दरूपे नमस्ते जगत्तारिणि त्राहि दुर्गे अनाथस्य दीनस्य तृष्णातुरस्य भयार्तस्य भीतस्य बद्धस्य जन्तोः त्वमेका गतिर्देवि निस्तारकर्त्री नमस्ते जगत्तारिणि त्राहि दुर्गे अरण्ये रणे दारुणे शत्रुमध्ये नले सागरे प्रान्तरे राजगेहे त्वमेका गतिर्देवि निस्तारनौका नमस्ते जगत्तारिणि त्राहि दुर्गे अपारे महादुस्तरेत्यन्तघोरे विपत्सागरे मज्जतां देहभाजां त्वमेका गतिर्देवि निस्तारहेतुर्नमस्ते जगत्तारिणि त्राहि दुर्गे नमश्चण्डिके चण्डदुर्दण्डलीला समुत्खण्डिता खण्डिता शेषशत्रोः त्वमेका गतिर्देवि निस्तारबीजं नमस्ते जगत्तारिणि त्राहि दुर्गे त्वमेका सदाराधिता सत्यवादिन्यनेकाखिला क्रोधना क्रोधनिष्ठा इडा पिङ्गला त्वं सुषुम्ना च नाडी नमस्ते जगत्तारिणि त्राहि दुर्गे नमो देवि दुर्गे शिवे भीमनादे सदा सर्वसिद्धिप्रदातृस्वरूपे विभूतिः शुचिकालरात्रिः सती त्वं नमस्ते जगत्तारिणि त्राहि दुर्गे शरणमसि सुराणां सिद्धविद्याधराणां मुनिमनुजपशूनां धस्युभिस्त्रासितानां नृपतिगृहगतानां व्याधिभिः पीडितानां त्वमसि शरणमेका देवि दुर्गे प्रसीद इदं स्तोत्रं मया प्रोक्तमापदुद्धारहेतुकं त्रिसन्ध्यमेकसन्ध्यं वा पठनाद्घोरसङ्कटात् मुच्यते नात्र सन्देहो भुवि स्वर्गे रसातले सर्वं वा श्लोकमेकं वा यः पठेद्भक्तिमान् सदा स सर्वं दुष्कृतं त्यक्त्वा प्राप्नोति परमं पदं पठनादस्य देवेशी किं न सिद्ध्यति भूतले सप्तराजमिदं देवी संक्षेपात् कथितं मया इति श्रीसिद्धेश्वरी तन्त्रे परमशिवोक्त श्रीदुर्गा आपदुद्धारस्तोत्रम्। ओं श्रीमात्रे नमः।